ॐ श्री ललिताम्बिकायै नमः। अस्य श्री ललिता दिव्यसहस्रनामस्तोत्रमाला महामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप् छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटे इति बीजं मध्यकूटे इति शक्तिः शक्तिकूटे इति कीलकं मूलप्रकृतिरिति ध्यानं श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलावाप्त्यर्थे जपे विनियोगः। ध्यानं सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखी वापीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् अरुणां करुणां तरङ्गिताक्षीं कृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृता मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। अथ श्रीललिता दिव्यसहस्रनामस्तोत्रम्। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरा मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कणत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभ मृगणाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाह चलन्मीनाबलोचना नवचम्पकपुष्पाभनासादण्डविराजिता ताराकान्तितिरस्कारिणासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिर्धनच्छदा शुद्धविद्यां कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीतिकामोद समाकर्ष दिगन्तरा निजसल्लापमाधुर्य विनिर्भत्सितकच्छपी मन्दस्मितप्रभापूरमज्जत्कामेश मानसा अनाकलित सादृश्य चुबुकश्री विराजिता कामेशबद्ध मांगल्य सूत्रशोभित कंदरा कनकांगद केयूर कमनीय भुजान्विता रत्नग्रेवय चिंता कलोल मुक्ता फलान्विता कामेश्वर प्रेम रत्न मणिप्रतिपनस्तनी नाभ्यालवाल रोमाली लतापद कुचद्वयी लक्ष्य रोमलतादारता समुन्नय मध्यमा स्तनभारदलन्मध्य पट्टबन्धवलित्रया अरुणारुण कौसुम्ब वस्त्रभास्वत्कटी रत्नकिङ्किणिकारम्य रशनादामभूषिता कामेशज्ञात सौभाग्य मार्दवोरुद्वयान्विता माणिक्यमकुटाकार जानुद्वय विराजिता इन्द्रगोपपरीक्षिप्त स्मरतूनाभजम्पिका गूढगुल्पा कूर्म पृष्ठ जयिष्णु प्रपदान्विता नकदीतिथि संचन्न नमज्जन तमोगुणा पदद्वय प्रभाजाल पराकृत सरोरुहा शिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा मराळी मन्दगमना महालावण्य शेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवास्वाधीनवल्लभा सुमेरुमध्ये शृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घात स्तूयमानात्मवैभवा बण्डासुरवदोद्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्दूरव्रजसेविता अश्वारूढाधिष्ठिता चक्रराजरतारूढ सर्वायुध परिष्कृता गेयचक्रतारूढ मन्त्रिणी परिसेविता కిరిచక్రతారూఢ దండనాథ పురస్కృత జ్వాలామాలిని కాక్షిప్త వహ్ని ప్రాకార మధ్యగా బండ సైన్యవదోద్యుక్త శక్తి విక్రమ హర్షిత నిత్య పరాక్రమాటోప నిరీక్షణ సముత్సుక బండపుత్రవదోద్యుక్త బాలా విక్రమనందిత కామేశ్ మంత్రిణ్యంబా విరచిత విషంగవదతోషిత విశుక్ర ప్రాణహరణ వారాహి వీరనందిత కామేశ్వర ముఖాలోక కల్పిత శ్రీ గణేశ్వర మహాగణేశ నిర్విఘ్న విఘ్నయంత్ర ప్రహర్షిత బండాసురేంద్ర నిర్ముక్త శస్త్ర ప్రత్యస్త్రవర్షిణి। कराङ्गुलिनकोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्ध सभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा हरणेत्राग्निसन्दग्ध कामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कण्ठाधक्कटिपर्यन्त मध्यकूटस्वरूपिणी शक्तिकूटेकतापन्न कट्यदोभागधारिणी मूलमन्त्रात्मिका मूलकूटत्रय कळेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचार तत्परा मूलाधारैक निलया ब्रह्मग्रन्थि विभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थि विभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तटिलता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी बिसतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्र निबानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निर्पप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमतनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया संशयज्ञी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमतनी निष्क्रिया निष्परिग्रहा निस्तुला निरचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टा दूरा दुराचार शमणी दोषवर्जिता सर्वज्ञा सान्द्र करुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारथिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्पा महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटि योगिनी गणसेविता मनुविद्या चंद्रविद्या चंद्रमंडल मध्यगा चारुरूपा चारुहासा चारुचंद्रकलाधरा चराचर जगन्नाथ चक्रराज निकेतना पार्वती पद्मनयना पद्मनाभ समप्रभा पंचप्रेतासनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञानघनरूपिणी ध्यान ध्यातृ ध्येय रूपा धर्माधर्म विवर्जिता विश्वरूपा जागरणी स्वपंती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविंद रूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पंचकृत्य परायणा भानुमंडल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आ ब्रह्मकीट जननी वर्णाश्रम विदायिनी निजाज्ञारूप निगमा पुण्या पुण्यफलप्रदा श्रुति सीमंत सिंधूरी कृतपादाब्जधूलिका सकलागम छन्दोः शुक्ति संपुट मौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिकानादि निधना हरिब्रह्मेन्द्र सेविता नारायणी नादरूप नामरूप विवर्जिता ह्रींकारी ह्रीमती हृद्या हेयोपाधेय वर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणी रस्या रणत्किङ्किनी मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसग्नि रामा रमणलम्पटा काम्या कामकलारूपा कदम्ब कुसुमप्रिया कल्याणी जगती कंदा करुणारससागरा कलावती कलालापा कांता कादंबर प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वादिका वेद वेद्या विंध्याचल निवासिनी विधात्री वेद जननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञ पालिनी क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वन्द्या वन्दारजन वत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचनी संवृताशेषभाषण्डा सदाचार प्रवर्तिका तापत्र्याग्निसन्तप्त समाह्लादन चन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दर विभूत ब्रह्माद्यानन्द सन्ततिः पराप्रत्यक्षति रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृंगाररस संपूर्णा जया जालंधर स्थिता ओड्यानपीठनिलया बिंदुमंडलवासिनी रहोयागक्रमाराध्या रहस्तर्पण तर्पिता सद्य प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडंगदेवता युक्ता षाड्गुण्य परिपूरिता नित्यक्लिन्ना निरुपमा निर्वाण सुखदायिनी नित्या षोडशिका रूपा श्रीकण्ठात् शरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमुदी भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्चक्तिश्चेतना रूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवृन्द निषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीम महिमा नित्य यौवनामशालिनी मदगुणित रक्ताक्षी मदपाटलगण्डभुः चन्दनद्रवदिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिर्पुष्टिर्मति धृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रू शोभनासुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना कट्वाङ्गादिप्रहरणा वदनैक समन्विता पायसाన ప్రియా త్వక్స్థా పశులోక భయంకరి అమృతాది మహాశక్తి సంవృతా డాకినీశ్వరి అనాహతాబ్జ నిలయ శ్యామాంబా వదనద్వయ దంష్టోజ్వలా క్షమాలాది ధరారుధిర సంస్థిత కాలరాత్ర్యాది శక్తో గవృతా స్నిగ్ధోదన ప్రియా మహావీరేంద్ర వరద రాకిన్యంబా స్వరూపిణి మణిపూరాబ్జ నిలయ వదనత్రయ సంహిత వజ్రాదికాయుధోపేత డామర్యాదిభిరావృత రక్తవర్ణ మాంసనిష్ఠ గుడాన్న ప్రీత మానస సమస్త భక్త సుఖదా లాకిన్యంబా స్వరూపిణి స్వాదిష్టానాము జగదా చతుర్వక్త్ర మనోహర శూలాధ్యాయుధ సంపన్న పీతవళ్ళాతి గర్విత మేధోనిష్ఠా మధుప్రీత బందిన్యాది సమన్విత దద్యన్నాసక్త హృదయ కాకినీ రూపధారిణి మూలాధారాంబుజారూఢ పంచవక్త్రాస్తి సంస్థిత అంకుశాది ప్రహరణ వరదాది నిషేవిత ముద్గౌదనాసక్త చిత్త సాకిన్యంబా స్వరూపిణి ఆజ్ఞా చక్రాబ్జ నిలయ శుక్లవర్ణ షడానన మజ్జా సంస్థాహం సవతి ముఖ్య శక్తి సమన్విత హరిద్రానేక రసిక హాకినీ రూపధారిణి సహస్రదళ పద్మస్థ సర్వవర్ణోపశోభిత సర్వాయుధరా శుక్ల సంస్థిత సర్వతోముఖి సర్వౌదన ప్రీత చిత్తా యాకిన్యంబా స్వరూపిణి స్వాహా స్వతామతిర్మేధ శృతి స్మృతిరుత్తమ పుణ్యకీర్తి పుణ్యలభ్య పుణ్యశ్రవణ కీర్తన పులోమజాచితా బంధమోచనీ బంధురాలక విమర్శ రూపిణి విద్యా వేదాది జగత్ ప్రసూః సర్వవ్యాధి ప్రశమణి సర్వమృత్యు నివారిణి అగ్రగణ్యా చింత్య రూప కలి కల్మషనాశిని కాత్యాయని కాలహంత్రి కమలాక్ష నిషేవిత తాంబూలపూరితముఖి దాడిమీ కుసుమ ప్రియా దాడిమీ కుసుమ ప్రభా మృగాక్షి మోహిని ముఖ్య మృడాని మిత్రరూపిణి నిత్యతృప్త భక్త నిధిర్నియంత్రి నిఖిలేశ్వరి మైత్ర్యాదివాసనా లభ్య మహాప్రళయ సాక్షిని పరాశక్తి పరానిష్ఠా ప్రజ్ఞానగణ రూపిణి మాద్వీపానాల సామత్త మాతృకావర్ణ రూపిణి మహాకైలాస నిలయ మృణాల మృదుదోలత మహనీయా దయామూర్తిర్మహాసామ్రాజ్యశాలిని ఆత్మవిద్యా మహావిద్యా శ్రీ విద్యా కామ సేవిత శ్రీ షోడశాక్షరి విద్యా త్రికూటా కామకోటికా కటాక్ష కింకరీ భూత కమలా కోటి సేవిత శిరస్థితా చంద్రనిభా బాలశ్చేంద్ర ధనుప్రభా హృదయస్థార విప్రఖ్యా త్రికోణాంతర దీపికా దాక్షాయణి దైత్యహంత్రి దక్షయజ్ఞ వినాశిని దరాందోళిత దీర్ఘాక్షి దరహాసోజ్వలన్ముఖి గురుమూర్తిర్గుణనిధిర్గోమాతా గుహ జన్మభుః దేవేశీ దండనీతిస్థా దహరాకాశ రూపిణి ప్రతిపన్ముఖ్య రాకాంత తిథి మండల పూజిత కళాత్మిక కళానాథ కావ్యాలాప వినోదిని సచామర రమావాణి సవ్య దక్షిణ సేవిత ఆదిశక్తి రమేయాత్మ పరమా పాపనాకృతి అనేక కోటి బ్రహ్మాండ జననీ దివ్య విగ్రహ. क्लींकारी केवला गुह्या कैवल्य पददायिनी त्रिपुरा त्रिजगन्वन्द्या त्रिमूर्तिस्तदशेश्वरी त्रक्षरी दिव्य गंधाढ्या सिंदूर तिलकांचिता उमा शैलेंद्र तनया गौरी गंधर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञान विग्रह सर्वा वेदांत संवेद्या सत्यानंद स्वरूपिणी लोपा मुद्राचिता लीला क्लुप्त ब्रह्मांड मंडला अदृश्यादृश्य रहिता विज्ञात्री वेदवर्जिता योगिनी योगदा योग्या योगानंदा युगंधरा इच्छाशक्ती ज्ञानशक्ती क्रियाशक्ती स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजा जैत्री लोकायात्रा विदायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मिकी स्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानंदा बलिप्रिया भाषारूपा बृहत्सेना भावा भाव विवर्जिता सुकाराध्या शुभकरी सुवेशा सुकाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राजदायिनी राजवल्लभा राजत्कृपा राजपीठा निवेशिता निजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी साम्राज्यदायिनी सत्यसंधा सागर मेखला दीक्षिता दैत्य शमनी सर्वलोकवशंकरी सर्वार्थधात्री सावित्री सच्चिदानंद रूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहांबा गुह्य रूपिणी सर्वोपाधि विनिर्मुक्ता सदाशिवपतिव्रता सांप्रदायेश्वरी साध्वी गुरुमंडल रूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणांबा गुह्यकाराध्या कोमलांगी गुरुप्रिया स्वतंत्रा सर्वतंत्रेशी दक्षिणामूर्ती रूपिणी सनकादि समाराध्या शिवाज्ञान प्रदायिनी चित्कलानंद कलिका प्रेमरूप प्रियवृता प्रेमरूप प्रियंकरी नाम पारायण प्रीता नंदी विद्या नटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिधा मुक्तिरूपिणी लास्य प्रियालयकरी लज्जारंभादि वंदिता भवदा वसुधा वृष्टिः पापारण्य दवानला दौर्भाग्यातूल वातूला जराध्वांतर विप्रभा भाग्याब्धि चंद्रिका भक्त चित्त केकी गणागणा रोग पर्वत दंबोली मृत्युधारु कुटारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चंडिका चंड मुंडासुर निषूदिनी क्षराक्षरात्मिका सर्वा लोकेशी विश्वधारिणी त्रिवर्गधात्री सुभगा त्र्यंबका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्ध जपा पुष्प निभाकृतिः ओजोवती द्युतिधरा यज्ञरूप प्रियवृता दुराराध्या दुरादर्शा पाटली कुसुम प्रिया महती मेरु निलया मंदार कुसुम प्रिया वीराराध्या विराड रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराक्रासा प्राणदा प्राणरूपिणी मार्थांड भैरवाराध्या मंत्रिणी न्यस्तराजदुः त्रिपुरेशी जयत्सेना निस्त्रैगुण्य परापरा सत्यज्ञानानंद रूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी कलानिधि काव्य कला रसज्ञा रससेवतिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परंज्योतिः परंदाम परमानुत्परात्परा पाशहस्ता पाशहंत्री परमंत्र विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसंसिका सत्यव्रता सत्यरूपा सर्वांतर्यामिनी स्वती ब्राह्मणी ब्रह्मजननी बहुरूपभुजार्चिता प्रसवित्री प्रचण्डज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणधात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता व्यत्प्रसूः मुकुन्दा मुक्ति निलया मूल विग्रह रूपिणी भावज्ञा भवरोगग्नि भवचक्र प्रवर्तिनी छंदस्सारा शास्त्रसारा मंत्रसारा तलोदरी उदार कीर्ति रुद्धाम वैभवावर्ण रूपिणी जन्म मृत्यु जरा तप्त जन विश्रांति दायिनी सर्वोपाधि शांत्यतीत कलात्मिका गंभीरा गगनांतस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कांता कांतार्ध विग्रह कार्यकारण निर्मुक्ता कामकेली तरंगिता कनक कनक ताटंका लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्र प्रसादिनी अंतर्मुख समाराध्या बहिर्मुख सुदुर्लभा त्रयी त्रिवर्ग निलया त्रिस्ता त्रिपुरमालिनी निरामाया निरालंबा स्वात्मा रामा सदाश्रुतिः स्वर्गापवर्गदा शुद्ध संसार पंक निर्मज्ञा समुद्धरण पंडिता यज्ञप्रिया यज्ञकर्त्री यजमान स्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनि निलया कूटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीरा नैष्कन्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी। सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वाबाध्वी निवारिणी। स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता। चैतन्यार्घ्या समाराध्या चैतन्य कुसुम प्रिया। चैतन्य कुसुम प्रिया सदोदिता सदा तुष्टा तरुणादित्य पाटला। दक्षिणा दक्षिणाराध्या धरस्मेर मुकांबुजा। कौलिने केवलानर्घ्या कैवल्य पददायिनी। स्तोत्र प्रिया स्तुतिमती श्रुतिः संस्थित वैभवा। मनस्विनी मानवती महेशी मंगलाकृतिः। विश्वामाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परमोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पंचयज्ञ प्रिया पंचप्रेता मंचादिशायिनी। पंचमी पंचभूतेशी पंचसंख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शंभुमोहिनी। धराधर सुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बंदूक कुसुम प्रख्या बाला लीला विनोदिनी। सुమంగళి శుభకరి సువేషాఢ్యా సువాసిని। సువాసిన్యర్చన ప్రీత శోభనా శుద్ధ మానస। బిందు తర్పణ సంతుష్ట పూర్వజా త్రిపురాంబిక। దశముద్రా సమారాధ్య త్రిపురా శ్రీవశంకరి। జ్ఞానముద్రా జ్ఞానగమ్య జ్ఞానజ్ఞేయ స్వరూపిణి। జ్ఞానజ్ఞేయ స్వరూపిణి యోని ముద్రా త్రికండేశి త్రిగుణాంబ త్రికోణగా। అనగుద్భూత చారిత్ర వాంఛితార్థ ప్రధాయిని। అభ్యాసాతిశయ జ్ఞాత షడాద్వాతీత రూపిణి। ఆవ్యాజ కరుణామూర్తిరజ్ఞానాద్వాంత దీపిక। ఆ బాలగోప విదిత సర్వానుల్లంఘ శాసన। శ్రీ చక్రరాజ నిలయ శ్రీమత్ త్రిపుర సుందరి। శ్రీ శివ శివ శక్ష్యైక్య రూపిణి లలితాంబిక। ఏవం శ్రీ లలితా దేవ్య నామ్నాం సహస్రకం జగుః। ఇతి శ్రీ బ్రహ్మాండ పురాణే उत्तरखंडे श्री हयग्रीवागस्त्य संवाद्ये श्री ललिता रहस्य नाम स्तोत्र कथनं संपूर्णम्।